इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी नवदिल्ल्यां ज्ञानभारतमित्यस्मिन् विषये अन्ताराष्ट्रिय सम्मेलने सम्मिलितः। सः ज्ञानभारतं पोर्टल इति डिजिटल मञ्चस्य शुभारम्भोऽपि कृतवान्। श्री सीपी राधाकृष्णन् वर्यः भारतस्य 15तमस्य उपराष्ट्रपतिपदस्य शपथग्रहणं कृतवान्। प्रधानमन्त्रिणा नरेन्द्रमोदिना सीपी राधाकृष्णन् वर्यं नागरिकाणां सेवायां समर्पितस्य तस्य उपराष्ट्रपतिपदस्य कार्यकालाय शुभकामनाः प्रदत्ता। नेपालदेशे अन्तरिमसर्वकारस्य प्रधानमन्त्रिणः नियुक्तये संवादः द्विदिनानन्तरम् अपि निष्कर्षे न प्राप्तः। अपि च फिडे ग्रैंड स्विस चेस प्रतियोगितायां भारतीयः ग्रैंड मास्टर निहाल सरीन इत्येषः परम मधुसूदलु इत्यमुं पराजित्य सप्तमचरणस्य अनन्तरम् अग्रतां प्राप्नोत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी नवदिल्ली नगरे ज्ञानभारतमित्यस्मिन् विषये अन्ताराष्ट्रिय सम्मेलने सम्मिलितः। सः पाण्डुलिप्याः अङ्कीकरणस्य, संरक्षणस्य, ज्ञानपरिवेषणस्य च त्वरितरूपेण निष्पादनाय समर्पितं ज्ञानभारतं पोर्टल इति डिजिटल मञ्चस्य शुभारम्भोऽपि कृतवान्। अथ अस्मिन् अवसरे सभां च सम्बोधयिष्यति। अवधेयं यत् पाण्डुलिपि परम्परायाः माध्यमेन भारतस्य ज्ञानपरम्परायाः पुनः प्राप्तिः इत्यस्मिन् विषये ह्यः एव त्रिदिवसीय सम्मेलनस्य आरम्भः अभवत्। सम्मेलनमाध्यमेन भारतस्य अप्रतिम पाण्डुलिपि सम्पदः पुनः सम्पुष्टीकरणस्य मार्गेषु विचारं कर्तुं वैश्विकज्ञानसंवादस्य हृदये स्थापयितुं च प्रमुख विद्वांसः, संरक्षणविदः, प्रौद्योगिकीविदः, नीतिविशेषज्ञाः च एकत्र आगताः सन्ति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य राष्ट्रपतिभवने आयोजिते शपथग्रहणसमारोहे श्री सीपी राधाकृष्णन् वर्यं भारतस्य 15तमस्य उपराष्ट्रपतिपदस्य शपथग्रहणं कारितवती। I, Chandraviram Ponnusamy Radhakrishnan, do swear in the name of God do swear in the name of God that I will bear true faith and allegiance that I will bear true faith and allegiance to the Constitution of India to the Constitution of India as by law established, as by law established, and that I will faithfully discharge the duty and that I will faithfully discharge the duty upon which I am about to enter. upon which I am about to enter. अस्मिन् शपथग्रहण समारोहे प्रधानमन्त्री नरेन्द्र मोदी, पूर्व राष्ट्रपतिः रामनाथ कोविन्दः, पूर्व उपराष्ट्रपतिः जगदीप धनखड़ः, अमित शाहः, राजनाथ सिंहः, जेपी नड्डा, नितिन गडकरी एवं अन्येऽपि केन्द्रीयमन्त्रिणः उपस्थिताः आसन्। शपथग्रहणानन्तरम् उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः राजघाटस्थले महात्मा गान्धिने पुष्पाञ्जलिं समर्पितवान्। तेन सदैव अटलेत्यत्र पूर्वप्रधानमन्त्रिणम् अटल बिहारी वाजपेयी वर्यम् अपि श्रद्धाञ्जलिः समर्पिता। अवधेयं यत् अस्य मासस्य 9 दिनाङ्के उपराष्ट्रपतिः निर्वाचने श्री राधाकृष्णन् वर्येण 52,400 मतानि सम्प्राप्य तेन वी सुदर्शन रेड्डी वर्यं 52,100 मतैः पराजितम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना सीपी राधाकृष्णन् वर्यं नागरिकाणां सेवायां समर्पितस्य तस्य सफल उपराष्ट्रपतिपदस्य कार्यकालाय शुभकामनाः प्रदत्ताः। श्रीमोदिना एकस्मिन् सोशल मीडिया सन्देशे उक्तं यत् श्री राधाकृष्णन् वर्यः एकः समर्पितः लोकसेवकः अस्ति। तेन स्वकीयं सम्पूर्णं जीवनं राष्ट्रनिर्माणे, सामाजिककार्ये, लोकतन्त्रं सुदृढीकरणे समर्पितम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
प्रधानमन्त्री नरेन्द्र मोदी श्वः आरभ्य अस्य मासस्य 15 दिनाङ्कपर्यन्तं मिजोरम मणिपुर असम पश्चिम बंगाल बिहार राज्यानां यात्रां करिष्यति। मिजोरम राज्यस्य प्रवासकाले प्रधानमन्त्री 9,सहस्रकोटिरूप्यकाणां बहुविध विकास परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति। सम्प्रति प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां ज्ञानभारतमित्यस्मिन् विषये अन्ताराष्ट्रिय सम्मेलनं सम्बोधयन् अस्ति। इवेंट नहीं है, ज्ञान भारत मिशन भारत की संस्कृति, साहित्य और चेतना का उद्घोष बनने जा रहा है। हजारों पीढ़ियों का चिंतन मनन, भारत के महान ऋषियों, आचार्यों और विद्वानों का बोध और शोध, हमारी ज्ञान परंपराएं, हमारी वैज्ञानिक धरोहरें, ज्ञान भारतम मिशन के जरिए हम उन्हें डिजिटाइज करने जा रहे हैं। मैं इस मिशन के लिए सभी देशवासियों को बधाई देता हूं। प्रधानमन्त्री मणिपुरस्य प्रवासकाले सः 800 कोटिरूप्यकाणां बहुविध विकास परियोजनानाम् उद्घाटनं करिष्यति। असम राज्यस्य प्रवासावधौ श्रीमोदी राजधान्यां गौहाटी नगरे डॉक्टर भूपेन हजारिका वर्यस्य 100तमस्य जन्मवार्षिकोत्सवे भागं ग्रहीष्यति। अस्मिन् अवसरे सः एकां सभाम् अपि सम्बोधयिष्यति। प्रधानमन्त्री राज्ये 18,000 कोटिरूप्यकाणां प्रमुख आधारभूत संरचनायाः औद्योगिक विकासस्य च परियोजनानाम् उद्घाटनं शिलान्यासं चापि करिष्यति। यात्रायाः अन्तिमे चरणे प्रधानमन्त्री पश्चिम बंगाल राज्यं गत्वा राजधान्यां कोलकाता नगरे 16तमस्य कम्बाइन्ड कमाण्डर्स् सम्मेलनस्य उद्घाटनं करिष्यति। श्रीमोदी बिहार राज्ये गत्वा पूर्णिया विमानस्थानकस्य नूतनस्य टर्मिनल भवनस्य उद्घाटनं करिष्यति। सः राष्ट्रिय मखाना मण्डलम् अपि उद्घाटयिष्यति तथा च पूर्णिया नगरे प्रायः 37,000 कोटिरूप्यकाणां बहुविध विकास परियोजनानाम् उद्घाटनं करिष्यति। नेपालदेशे अन्तरिम सर्वकारस्य प्रधानमन्त्रिणः नियुक्तये जेन्जी प्रतिनिधीनां नेपाल सेनाध्यक्षस्य आशिकराज सिगडेल इत्यस्य नेपाल राष्ट्रपतिनः रामचन्द्र पौडेलस्य च मध्ये संवादः द्विदिनानन्तरम् अपि निष्कर्षे न प्राप्तः। गतरात्रौ राष्ट्रपतिः अध्यक्षः देवराज घिमिरे च संयुक्तवक्तव्ये उक्तवन्तौ यत् वर्तमानस्थितौ संविधानस्य अन्तर्गतं समाधानम् अन्विष्यते, संसदः विघटनविषये चर्चायां न कोऽपि निर्णयः सञ्जातः। मॉरिशस देशस्य प्रधानमन्त्री डॉक्टर नवीन चन्द्र रामगुलामः अयोध्यायां सम्प्राप्त्यानन्तरं श्रीरामचन्द्रस्य मन्दिरे पूजार्चनां कृतवान्। अन्ताराष्ट्रिय महर्षि वाल्मीकि विमानस्थले मुख्यमन्त्री योगी आदित्यनाथः, कृषिमन्त्री सूर्यप्रतापश्च तस्य पारम्परिकरीत्या स्वागतं विहितवन्तौ। डॉक्टर नवीन चन्द्र रामगुलामः श्रीरामचन्द्रस्य मन्दिरे पूजार्चना कृत्वा अन्ताराष्ट्रिय महर्षि वाल्मीकि विमानस्थलेन देहरादूनाय सम्प्राप्तवान्। छत्तीसगढ़राज्ये माओवादीनां सुरक्षाबलानां च मध्ये जाते संघर्षे 2 माओवादिनौ मारितौ। बस्तर संभागस्य बीजापुरमण्डले जनपदस्य दक्षिण-पश्चिमक्षेत्रे माओवादिनः उपस्थितेः सुरक्षाबलेन गुप्तसूचना प्राप्ता आसीत्। सुरक्षा सेनानां संयुक्तदलम् अन्वेषणकार्यार्थं प्रस्थितम् आसीत्। अद्य प्रातः उभयोः मध्ये द्वन्द्वं समारब्धम्। सुरक्षाबलेन अस्मिन् क्षेत्रे अन्वेषणावधौ मृतानां माओवादिनां शवाः प्राप्ताः। एतदतिरिच्य स्थानात् एकं राइफल विस्फोटकानि च प्राप्तानि सन्ति। अस्मिन् क्षेत्रे अन्वेषणकार्यम् अधुनापि प्रचलति। प्रत्येकस्य भारतस्य मार्गः क्रीडाङ्गणः भवितुम् अर्हति तथा च प्रत्येकः मञ्चः भारतस्य ध्वजारोहणस्य साक्षी भवितुम् अर्हति इति युवप्रकरणानां क्रीडामन्त्री डॉक्टर मनसुख माण्डविया उक्तवान्। फिडे ग्रैंड स्विस चेस प्रतियोगितायां भारतीयः ग्रैंडमास्टर निहाल सीरेन इत्येषः 7मचरणस्य अनन्तरम् अग्रतां प्राप्नोत् इति वार्ताः।